सुप्रभात मित्रों, नमः संस्कृताय। स्वागत है आप सबों का सरल संस्कृत संभाषण इस यूट्यूब चैनल पे। और मित्रों, आज का ताजा समाचार हम संस्कृत में सुनेंगे। संप्रति वार्ता श्रूयन्ता। नदीषु प्रवाहो जातः। बेंगलुरु राज्यस्य बह्वीषु नदीषु प्रवाहो दृश्यते। विशेषतः कपिला नद्यां नंजनगुडु सत्तूरु नंजनगुडु सुत्तूरु क्षेत्रादिषु प्रदेशेषु प्रवाहभीतिः जनान् बाधते। नाना तटाकाः पूर्णदेशीयाः। अतो यदि वृष्टिः अनुवर्तिष्यते तर्हि महती हानिः स्यात्। तटस्थाः जनाः जागरूकाः स्युः इति सर्वकार घोषितवान्। अनेकेषु प्रदेशेषु गृहाणां निपतनेन जनाः मृताः। वाहन अपघातानां संख्या च वर्धते। सुवृष्ट्या तटाकाः पूर्णाः पृथिवी सस्यशालिनी इति कृषिवलाः सन्तुष्टाः। प्रवाह पीडितानां क्लिष्टस्य निवारणाय तत्र तत्र पालना केन्द्राणि आरब्धानि। गुरुवारे मैसूरुनगरे कस्यचित् गृहस्य प्राकारभित्तिः निपतिता। श्रोतारः अग्रे मुख्यवार्तां शृणुमः। विदेशे जनौषधि केन्द्रम् उद्घाटयत् मारिशम्। भारतस्य विदेशांग व्यवहाराणां सचिवः डॉक्टर एस जयशंकरः जुलाई मासस्य 18 दिनाङ्के मारिशस् देशे प्रथमं सागरोत्तर जन औषधि केन्द्रम् उद्घाटयत्। प्रधानी उद्घाटना समारंभे मारिशस् देशस्य प्रधानी प्रविन्द कुमार जुग्राथ भागी अवर्तत। समारंभे भाषमाण सचिव प्रधानिना नरेंद्र मोदी आश्वासनानुसारमेव जनौषधि केन्द्रम् उद्घाटितम् अस्ति। भारत मारिशस् देशयोः आरोग्य दायित्ववर्धनाय योगक्षेम समेधनाय च केन्द्र इदं सहकरोति। न्यूनमूल्येन भारते उत्पादितानि औषधानि केन्द्रम् इदं वितरति इति अभिप्रैत्। तस्मात् कार्यक्रमात् प्राक् मारिशस् देशस्य ग्रांड बोइस नगरे भारतीयानुदानस्य साहाय्येन आरब्धां वैद्यकीय योजनामपि उदजीघटत्। तदाशायम् उपक्रमः भारत मारिशस् देशयोः स्नेहम् अभिव्यनक्ति। अनया योजनया ग्रांड बोइस प्रदेशे वास्तव्याः 16,000 जनाः द्वितीयारोग्य सेवां लप्स्यन्ते। आरोग्याय आद्यता सर्वदा देया। वयम् एतदर्थं गर्वम् अनुभवामः। वयं सर्वे आरोग्य प्रज्ञाम् आप्नुमः इति अभाणि। प्रिय श्रोतारः, अग्रे सरामः। भूचलनं मन्दं जातं। नवदेहले वायुगुण परिवर्तनेन सभ्यावयमानानां नैसर्गिक विपदां विषये जगत् आतंकं प्राप्नोत्। तन्मध्ये एव भूमेः चलनमपि व्यस्तम् इति आघातकरम् अंशं विज्ञानिनो प्राकटयत्। दक्षिणोत्तरयोः ध्रुवप्रदेशे विद्यमानाः हिमखण्डाः जागतिकतापमानाधिक्येन स्रवन्तः सन्ति। परिणामतः तत्रस्थं जलं भूमध्यरेखायां प्रवहति। एतत् प्रवहनं भूमेः संतुलनं व्यत्यस्तम् अकरोत्। अतः भूमेः परिभ्रमणम् ईषदिव निधानं भूत्वा भूमेः परिभ्रमणकक्षापि परिवर्तिता इति विज्ञानिनो असूचयन्। स्विट्जरलैंड देशस्य ETH जुरिच् विश्वविद्यालयस्य विज्ञानिभिः कृते संशोधनाध्ययने एतेषाः प्रकाशनं नीता। विज्ञानिनः स्वशोधनाविषये नेचर जियो साइंस नियतकालिक पत्रिकायां प्रकटनम् अकुर्वन्। वायुगुणव्यत्यासः भूमेः परिभ्रमणे परिणामं जनयन् अस्ति। यतः भूमेः चलनं किञ्चित् मन्दं भूत्वा दिवाशमयः अधिको जातः। भूमेः परिभ्रमणकक्षापि व्यत्यस्ता सञ्जाता। श्रोतारबन्धवश्च अग्रे सरामः। विस्फोटेन योधौ हुतात्मनौ। बीजापुरम्
छत्तीसगढ़ से बीजापुर मंडले गुरुवासरे नक्सले स्थापितेन भूम्यन्तर्गतेन स्फोटकस्य स्फोटे स्फोटनेन विशेष कार्याचरण दलस्य योधौ मृतौ बीजापुर सुकमा दंतेवाड़ मंडलानां सन्धौ विद्यमाने अरण्ये विशेषकारी दलम् आरक्षक दलम् राज्यद्वयस्य आरक्षक दलानि सीआरपीएफ कोब्रा कमांडो मिलित्वा नक्सल विरोधी कार्याणि कृत्वा प्रत्यागमने तारे प्रदेशे बुधवारे रात्रो स्फोट समदन्। प्रिय श्रोतारा बंधवश्च अग्रे नूतन वार्तां वयं पठा। आद्यता देया वाशिंगटन विश्व संस्थायाः महाप्रधान कार्यदर्शी आंटोनिया गुटेरस गाजा प्रदेशस्य निरन्तरकलह समस्या परिहाराय राजकीय दिशा नवीकृताद्यता देया इति आगृह्णात्। गाजा प्रदेशस्य संघर्ष विषये भद्रता मंडल्यां सभायोजिता अवर्तत। तत्र संयुक्त संस्थानस्य सांसदः कुर्टे नेराटे वर्यः अन्ताराष्ट्रीय न्याय विषये विश्व संस्थायाः निर्णयानाम् अनुसारेण आक्रमणस्य स्थगनदिशि परिहाराः मार्गणीयाः इति अकथयत्। संघर्षः वर्धमानः अस्ति, न्यायबाहिः अव्यवहाराः अपि विद्यन्ते, अतः त्वरितगत्या परिहारः अवलोक्येत इति अपि सः अवादीत्। प्रवेशानुमतिपत्रं नापेक्षते बेलारस् देशः 35 यूरोप खण्डस्य देशेभ्यः प्रवेशानुमति पत्र रहित प्रवेश दानस्य नीतिं पर्यचाययत्। विदेशांग सचिवालयस्य भणितौ असौ अंशः विद्यते। जुलै मासस्य 19 दिनाङ्कात् आरभ्य डिसेम्बर मासस्य 31 दिनाङ्कपर्यन्तं नीतिः स्थास्यते। यूरोप खण्डस्य 35 देशानां नागरिकाः प्रवेशानुमति पत्रेण विना 30 दिनपर्यन्तं बेलारस् देशे स्थातुम् अर्हन्ति। मुक्ततां, शान्तिम्, उत्तमं प्रातिवेशिक परिसरं च निर्मातुं बद्धता प्रदर्शनाय, उद्योगिनां विनिमय नीतेः सरलीकरणाय च बेलारस् देशस्य अध्यक्षः अलेक्साण्डर लुकाशेंको वर्यः इमां नीतिं तात्कालिकरीत्या समरचयत्। अतः डिसेम्बर मासपर्यन्तं मार्गद्वारा, लोहपथयानद्वारा च ये केऽपि प्रवासिनः बेलारस् देशम् आगन्तुं शक्नुवन्ति। रत्नभण्डार स्थलान्तरं सम्पन्नं पुरी जगत् प्रसिद्धे ओडिशायाः पुरी जगन्नाथ मन्दिरे 46 वर्षानन्तरं सद्य रहस्य रत्नभण्डारम् उद्घाटितम्। तत्र स्थाने अमूल्य रत्नाभरणानि, स्वर्ण रजत वस्तूनि च परं सुरक्षा प्रकोष्ठं प्रति स्थानान्तरितानि। रत्नभण्डारस्य अन्तर्रहस्य सुरङ्गः भूत्वा तत्र इतोपि आभरणानि स्युः इति कथ्यते। अतः भण्डारस्य समीकरणकार्यात् पूर्वं भारतीय पुरातत्व सर्वेक्षणालयः सुरङ्गार्थं शोधं करिष्यति। अति आधुनिकानि उपकरणानि उपयुज्य सुरङ्गस्य शोधकार्यं करिष्यते। तदनन्तरं रत्नभण्डारस्य समीकरणं प्रवर्तिष्यते। श्रोतारा, अग्रे नूतनां वार्तां पठामः। प्रियमित्राणि, सम्प्रति वार्ताः समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतं। नमो नमः।